सर्वेभ्यः नमो नमः सुस्सायं च। अद्य पुराणलक्षणं पठामः। स्त्रीशूद्रद्विजबन्धूनां न वेदश्रवणं मतं तेषामेव हितार्थाय पुराणानि कृतानि च इति देवी भागवतम्। पुरातनवृत्तान्तकथनरूपमाख्यानं पुराणं। प्राचीनकाले यज्जीवितमासीत् तदेव पुराणम् इत्युच्यते। निरुक्तकारानुसारं यत् प्राचीनमपि नवीनमिव प्रतिभाति तदेव पुराणम्। मत्स्यपुराणे कथितं पुरातनस्य कल्पस्य पुराणानि विदुर्बुधाः इति। एवं प्रकारेण यद्यपि पुराणस्य विभिन्नानि व्युत्पत्तिलभ्यानि अर्थानि प्रचलन्ति, तथापि प्रकृतिदृष्ट्या तस्य लक्षणं भिन्नप्रकारेण परिकल्पितमस्ति। तच्च पञ्चलक्षणात्मकं। यथा मत्स्यपुराणे सर्गश्चाधविसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम्। अर्थात् यत्र जगतः प्रागवस्थामनुक्रम्य विकासक्रमैतिह्यविवरणं सर्गादिरूपेण वाक्यजालं तत्पुराणम्। जगतः सकलवस्तूनाम् उत्पत्तिः सर्गः, तद्विपरीतः प्रलयः, ऋषीणां देवानां च कुलपरम्परावर्णनं वंशः, सृष्टेः कालमानानां मनूनां वर्णनं मन्वन्तरम्, महर्षि राजर्षि राज्ञां च चरित्रवंशपरम्परावर्णनं वंशानुचरितम्। श्रीमद्भागवते तु दशलक्षणात्मकं पुराणम् इति प्रोक्तं। यथा सर्गश्चाधविसर्गश्च वृत्तिः रक्षान्तराणि च वंशो वंशानुचरितं संस्थाहेतुरपाश्रयः दशभिर्लक्षणैर्युक्तं पुराणं तद्विदो विदुः केचित् पञ्चविधं ब्रह्मन् महदल्पव्यवस्थया। अर्थात् पुराणं दशलक्षणं भवति। यथा सर्गः, विसर्गः, वृत्तिः, रक्षा, अन्तराणि, वंशः, वंशानुचरितं, संस्था, हेतुः, अपाश्रयः च। पुनश्च श्रीमद्भागवतस्य द्वितीयस्कन्धेऽपि पुराणस्य दशलक्षणमुक्तमस्ति। यथा अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः इति। अनेन श्लोकेन कथितानि नामानि यथा सर्गः, विसर्गः, स्थानं, पोषणम्, ऊतयः, मन्वन्तरम्, ईशानुकथा, निरोधः, मुक्तिः, आश्रयः च। अत्र उभयोः प्रतिपादितानि नामानि असमानेऽपि तेषां भावः समानः अस्ति। पुराणानां पर्यालोचनया प्रतीयते यत् प्राचीनकाले जनकल्याणार्थं शास्त्रसम्बन्धिन्यौ द्वे धारे प्रचलिते आस्ताम्। एका ऋषिधारा, द्वितीया च मुनिधारा। ऋषिभिः वेदं गृहीत्वा तस्य सुरक्षायाः भारः गृहीतः, तथा मुनिभिः पुराणं गृहीत्वा प्रवचन प्रचार प्रसारस्य च कार्यं कृतम्। कथ्यते यथा मार्कण्डेयपुराणे उत्पन्नमात्रस्य पुरा ब्रह्मणो व्यक्तजन्मनः पुराणभेदान् वेदांश्च मुखेभ्यो नु विनिसृताः वेदान्
महर्षयस्तस्मात् जगृहुस्तस्य मानसाः पुराणं जगृहुश्चाद्या मुनयस्तश्च मानसाः इति। सर्गः सृज धातोः खञ् प्रत्यये सर्गः इति रूपं भवति। जगतः सकलवस्तूनाम् उत्पत्तिः सर्गः। श्रीमद्भागवतपुराणानुसारं सर्गस्य स्वरूपं निरूप्यते यत् अव्याकृतगुणक्षोभान् महतस्त्रिवृतोऽहमः भूतमात्रेन्द्रियार्थानां सम्भवः सर्ग उच्यते इति। अस्य तात्पर्यमस्ति यदा मूलप्रकृतिलीनः गुणः क्षुब्धः भवति तदा तस्याः महत्तत्त्वस्य उत्पत्तिः भवति। तस्मात् सत्त्वरजस्तमो गुणानाम् अहङ्कारम् उत्पद्यते। ततः त्रिविधेभ्यः अहङ्कारेभ्यः पञ्चतन्मात्राणि 11 इन्द्रियाणि पञ्चमहाभूतानि च उत्पद्यन्ते। प्रतिसर्गः प्रति उपसर्ग सृज धातोः खञ् प्रत्यये प्रतिसर्गः इति रूपं सिद्ध्यति। प्रतिसर्ग इति शब्देन सृष्टेः लयः उत प्रलयस्य सृष्टेः पुनः उद्भवस्य च वर्णनम् अभीष्यते। अस्य ब्रह्माण्डस्य प्रलयः चतुर्विधः नैमित्तिकः, प्राकृतिकः, नित्यम्, आत्यन्तिकः चेति। येन प्रकारेण एकस्मात् बीजात् अपरस्य बीजस्य उत्पत्तिः भवति तथा एव एकस्मात् जीवात् अपरस्य जीवस्य सृष्टिः भवति। परमेश्वरस्य अनुग्रहात् ब्रह्मा चराचरशरीरात्मकोपाधिविशिष्टजीवं सृजति। इयमेव प्रक्रिया विसर्गः इति कथ्यते। श्रीमद्भागवतपुराणानुसारं प्रतिसर्गस्य विसर्गस्य च लक्षणं भवति पुरुषानुगृहीतानामेतेषां वासनामयः विसर्गोऽयं समाहारो बीजाद्बीजं चराचरं नैमित्तिकः प्राकृतिको नित्यम् आत्यन्तिको लयः संस्थेति कविभिः प्रोक्ता चतुर्थास्य स्वभावतः। वंशलक्षणं वमति उद्गिरति इत्यर्थस्य वम धातोः श प्रत्यये वंश इति रूपं सिद्ध्यति। वंशशब्देन नृपाणां, ऋषीणां, देवादीनां च वंशावल्या वर्णनम् इष्टमस्ति। अर्थात् सर्वेषां राज्ञां भूतभविष्यवर्तमानकालिकी सन्तानपरम्परा वंशनाम्ना अभिधीयते। श्रीमद्भागवतपुराणानुसारं वंशलक्षणम् अस्ति राज्ञां ब्रह्मप्रसूतानां वंशस्त्रैकालिकोऽन्वयः इति। मन्वन्तरं मनु इत्यनेन सह अन्तरम् इति शब्दस्य योगेन मन्वन्तरम् इति रूपं सिद्ध्यति। मन्वन्तरशब्देन प्रत्येकस्य मनोः कालः इत्यर्थः। तेषां विविधानां वृत्तानां सुव्यवस्थितम् उल्लेखः वर्णनं च मन्वन्तरशब्देन अभीष्टं वर्तते। श्रीमद्भागवतपुराणानुसारं मन्वन्तरस्य लक्षणम् अस्ति मन्वन्तरे मनुर्देवा मनुपुत्रासुरेश्वरः ऋषयोंशावतारश्च
हरेः षड्विधमुच्यते इति। अर्थात् मनु, देवता, मनुपुत्र, इन्द्र, सप्तर्षि, भगवदंशाः च इत्यादिभिः युक्तः समयः मन्वन्तरम् इति कथ्यते। वंशानुचरितम्। अत्र विशिष्टवंशोत्पन्नानां नृपादीनां विशदतया विशिष्टं चरितं वर्ण्यते। श्रीमद्भागवतपुराणानुसारं वंशानुचरितस्य लक्षणम् अस्ति वंशानुचरितं तेषां वृत्तं वंशधराश्च ये इति। वंशानुचरिते सूर्यचन्द्रादिवंशजानां राज्ञां तद्वंशधराणां च जीवनचरितं सविस्तरं प्रतिपाद्यते। पुराणेषु वंशानुचरितस्य महती आवश्यकता विद्यते। श्रीमद्भागवतपुराणे पुराणं दशलक्षणमिति प्रतिपाद्यते। श्रीमद्भागवतपुराणानुसारं दशलक्षणस्य वर्णनं यथा पुराणलक्षणं ब्रह्मन् महर्षिभिर्निरूपितं शृणुष्व बुद्धिमाश्रित्य वेदशास्त्रानुसारतः सर्गश्चाथ विसर्गश्च वृत्तिः रक्षान्तराणि च वंशो वंशानुचरितं संस्थाहेतुरपाश्रयः दशभिर्लक्षणैर्युक्तं पुराणं तद्विदो विदुः केचित् पञ्चविधं ब्रह्मन् महदल्पव्यवस्थया इति। वृत्तिः स्त्रीलिङ्गरूपं वर्तते। वृ धातोः तिन् प्रत्यये वृत्तिः इति रूपं सिद्ध्यति। अत्र वृत्तिशब्देन जीवानां कृत्याकृत्यवर्णनं भोजनाच्छादनादिकं तेषां जीवननिर्वाहोपायाः हेयोपादेयादिकं च निरूप्यन्ते। श्रीमद्भागवतपुराणे कथ्यते च वृत्तिर्भूतानि भूतानां चराणामचराणि च कृता स्वेन नृणां तत्र कामचोदनयापि वा इति। तत्र काचित् वृत्तिः स्वेच्छया स्वीक्रियते, काचित् च शास्त्रानुसारतः जीविकानिर्वाहार्थं वा। रक्षा रक्षधातोः भावे अकारः तेन सह टाप् प्रत्ययस्य योगेन रक्षा इति शब्दः भवति। अत्र वेदादीनां वर्णितवैदिकधर्माणां च रक्षार्थं विष्णोः अवतारस्य वर्णनं भवति। अवतारग्रहणस्य विष्णोः वेदसमर्थकानां पुण्यात्मनां रक्षायाः विरोधिनां संहारस्य च वर्णनं भवति। यथा उच्यते श्रीमद्भागवतपुराणे रक्षाच्युतावतारेह विश्वस्यानुयुगे युगे तिर्यङ्मर्त्यर्षिदेवेषु हन्यन्ते यैस्त्रैद्विषः इति। संस्था सम उपसर्गपूर्वेण स्थाधातोः अङ् प्रत्यये टाप् प्रत्यये च संस्था इति रूपं सिद्ध्यति। अत्र संस्था शब्देन सर्गस्य अस्य प्रलयस्य वर्णनम् अभीष्टमस्ति। प्रलयश्च चतुर्विधः भवति। नैमित्तिकः, प्राकृतिकः, नित्यः, आत्यन्तिकः च। हेतुः हि अधिकं तुनु जन्महेतवः इत्यर्थः। हेतुशब्देन जीवनस्य ग्रहणं भवति। जीवः संसारसृष्टेः कारणं। स्वादृष्टबलेन
स्व अदृष्टबलेन विश्वसृष्टेः तथा प्रलयस्य कारणत्वेन अयं ज्ञायते। अयम् अविद्याकर्मकारक इत्युच्यते। अत्र जाग्रत् स्वप्न सुषुप्ति दशानां वर्णनं भवति। तदुक्तं भागवते हेतुर्जीवोऽस्य सर्गादिरविद्याकर्मकारकः तं चानुशयिनं प्राहुरव्याकृतम् उतापरे इति। अपाश्रयः। अपाश्रयशब्देन तुरीयतत्त्वस्य ब्रह्मणो वर्णनम् अभीष्टमस्ति। जीवस्य तिस्रः वृत्तयः सन्ति: जाग्रदवस्था, स्वप्नावस्था, सुषुप्त्यवस्था च। एतासु तिसृषु अवस्थासु चैतन्यं निवसति। जाग्रदवस्थायां चैतन्यं विश्वनाम्ना, स्वप्नावस्थायां सुषुप्त्यवस्थायां च तैजसनाम्ना अभिधीयते। एतासु मायामयवृत्तिषु साक्षिरूपेण तुरीयतत्त्वरूपेण वा यल्लक्ष्यते तदेव ब्रह्म अत्र अपाश्रयशब्देन प्रोच्यते। उच्यते श्रीमद्भागवतपुराणे व्यतिरेकान्वयो यस्य जाग्रत्स्वप्नसुषुप्तिषु मायामयेषु तद्ब्रह्म जीववृत्तिष्वपाश्रयः इति। एवं पुराणलक्षणं समाप्तम्। धन्यवादः।